इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी श्वस्तनारभ्य मध्यप्रदेश बिहार असम प्रदेशानां त्रिदिवसीय यात्रायां भविष्यति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः सूचितवान् यत् केन्द्रीय पंजीयक सहकारी समित्याः प्रथमः क्षेत्रीय कार्यालयः पुणे नगरे उद्घाटयिष्यति। भारत पाकिस्तान देशयोः सेनाः जम्मूकश्मीरे सीमासु शान्तिं स्थापयितुं 21+2000तमवर्षस्य युद्धविरामसन्धेः सम्मानं कर्तुं सहमतिं प्रकटितवत्यः। अपि च धावनक्रीडायां गुलवीरसिंहेन बीयू टेरियर डीएमआर चैलेंज इत्येतस्यां पुरुषाणां 5000 मीटर परिमितायां धावनस्पर्धायां कीर्तिमानं स्थापितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी श्वस्तनारभ्य मध्यप्रदेश बिहार असम प्रदेशानां त्रिदिवसीय यात्रायां भविष्यति। श्रीमोदी श्वः मध्यप्रदेशस्य छतरपुर जनपदे बागेश्वरधाम चिकित्सा विज्ञानानुसन्धान संस्थानस्य आधारशिलां स्थापयिष्यति। सोमवासरे प्रधानमन्त्री बिहारस्य भागलपुर क्षेत्रे गमिष्यति। अत्रावसरे सः प्रधानमन्त्री किसान योजनायाः 29तमां देयराशिं प्रकाशयिष्यति। अतः परं प्रधानमन्त्री श्रीमोदी झुगोर बिनन्दिनी कार्यक्रमे भागग्रहणार्थं गुवाहाटी नगरं प्रति गमिष्यति। अयं कार्यक्रमः चायोद्योगस्य 200 वर्षाणां पूर्तेः प्रतीको वर्तते। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः सूचितवान् यत् केन्द्रीय पंजीयक सहकारी समित्याः प्रथमः क्षेत्रीय कार्यालयः पुणे नगरे उद्घाटयिष्यते। असौ अद्य पुणे नगरे जनता सहकारी बैंक इत्येतस्य हीरक जयन्त्याः समापन समारोहे प्रवदन् आसीत्। असौ अवोचत् यत् एवमेव देशस्य सहकारी बैंक इत्येतान् वित्तीय समस्यातः निष्कासयितुं तेषां च साहाय्यार्थं समर्थनाय च एकम् अम्ब्रेला इति संघटनं निर्मितमस्ति। एतत् संघटनं सर्वान् सहकारी बैंकान् सुदृढीकर्तुं कार्यं सम्पादयिष्यति। अर्बन कोऑपरेटिव बैंकों के लिए एक अम्ब्रेला संगठन का कई सालों से एक पेंडिंग इश्यू चलता था। परसों ही हमारी एक मीटिंग समाप्त हुई है। मैं एक शुभ समाचार देना चाहता हूं कि एक प्रकार से हमने 300 करोड़ की जमा राशि अम्ब्रेला संगठन में बनाने का, इकट्ठा करने का काम समाप्त कर दिया है। अत्रावसरे मुख्यमन्त्री देवेन्द्र फडणवीसः उपमुख्यमन्त्रिणौ अजित पवार एकनाथ शिन्दे इत्येतौ केन्द्रीय नागरिकोड्डयन राज्यमन्त्री मुरलीधर मोहोलः इत्यादयः च उपस्थिताः आसन्। सीमासु शान्तिं स्थापयितुं भविष्यकाले भ्रामकस्थितिं निवारयितुं उपायान् अन्वेष्टुं च 21+2000तमवर्षस्य युद्धविरामसन्धेः सम्मानं कर्तुं भारत पाकिस्तान देशयोः सेनाः सहमतिं प्रकटितवत्यः। नियन्त्रणरेखायाम् अन्ताराष्ट्रिय सीमायां च सद्यः एव सीमापारस्य गोलिका प्रहारस्य आईईडी घटनायाः तथा च अनेकानां घटनानाम् अनन्तरं उद्विग्नतां न्यूनीकर्तुं भारतीय पाकिस्तान सेनायाः प्रतिनिधयः ह्यः जम्मूकश्मीरस्य पूंछ जनपदे ब्रिगेड कमाण्डर इत्येतेः उपवेशनं समाचरितवन्तः। पूंछ जनपदं चक्कन्दाबाग क्रॉसिंग इति स्थानं सौहार्दपूर्णं वातावरणम् अस्थापयत्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। दिल्ली विश्वविद्यालयस्य दीक्षान्त समारोहे केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः प्रोक्तवान् यत् भारतं वैश्विकपटले नेतुं नवीन राष्ट्रिय शिक्षानीत्याः परिकल्पना संस्थापिता। नवदिल्ल्यां दिल्ली विश्वविद्यालयस्य 1,100तमं दीक्षान्त समारोहं सम्बोधयन् श्री प्रधानः सबलेन प्रतिपादितवान् यत् समग्रे हि देशे नवीनायाः राष्ट्रिय शिक्षानीत्याः क्रियान्वयनेन 47+2000तमवर्षपर्यन्तं भारतं विकसितराष्ट्रं निर्मातुं शक्यते इति।
भारत को बनाने के लिए, भारत को विश्व स्तर पे ले जाने के लिए माननीय प्रधानमंत्री नरेंद्र मोदी जी ने राष्ट्रीय शिक्षा नीति 2020 की परिकल्पना किया है। मैं बधाई देता हूं दिल्ली विश्वविद्यालय की नेतृत्व को। आपने अग्रसर रहे, यू आर द फ्रंट रनर फॉर द इम्प्लीमेंटेशन ऑफ नेशनल एजुकेशन पॉलिसी 2020। श्री प्रधानः 20-तमवर्षीयायाः राष्ट्रिय शिक्षानीत्याः साफल्येन अभिग्रहणे दिल्ली विश्वविद्यालयं भूरिशः प्रशंसितवान्। विश्वासं च प्रकटितवान् यत् अयं विश्वविद्यालयः भविष्यकाले दिल्ली नगरं प्रमुख ज्ञान केन्द्रस्य रूपेण विनिर्मातुं महत्वपूर्ण भूमिकां निभालयिष्यति। सम्प्रति श्रूयन्तां महाकुम्भ सम्बद्धाः वार्ताः। फेब्रुवरी मासस्य 26 दिनाङ्के महाशिवरात्र्योत्सवम् उद्दिश्य प्रयागराजस्य स्वरूपरानी नेहरू चिकित्सालये गहन चिकित्सा विभागे शयनासनानां संख्या 47,100 परिमितं यावत् समेधिता। अस्माकं संवाददात्रा विज्ञापितं यत् महाकुम्भावसरे ससमये चिकित्सा सुविधा प्रदानार्थम् उत्तरप्रदेश सर्वकारेण अयं पदक्षेपः सन्धारितः। मोतीलाल नेहरू चिकित्सकीय महाविद्यालयस्य संचार माध्यम प्रभारिणा डॉक्टर संतोष सिंहेन विज्ञापितं यत् SRN इत्यस्मिन् चिकित्सालये अभिघातोपचारस्य संवातकस्य च सौविध्यं 24 होरां यावत् समुपलब्धं विद्यते। आपत्कालिक चिकित्सा दलानि समेत्य एते विभागाः अत्याधुनिकोपकरणैः संवलिताः सन्ति। अपरत्र श्रद्धालूनां बृहत्तमां संख्यां समाश्रित्य उत्तरप्रदेश माध्यमिक शिक्षा परिषदा 24 दिनाङ्के प्रयागराजे 10-12 कक्षयोः परीक्षा स्थगिता। अवशिष्टेषु जनपदेषु परीक्षा पूर्वनिर्धारित कार्यक्रमानुसारी एव प्रचलिष्यन्ति। संस्कृत वार्ता कक्षतः जतिन शर्मा। प्रधानमन्त्री नरेन्द्र मोदी आगामिनि मासे मॉरिशस देशस्य 57तमे राष्ट्रिय दिवस समारोहे मुख्यातिथिः भविष्यति। मॉरिशस देशस्य प्रधानमन्त्री नवीन रामगुलामः मॉरिशसस्य संसदं सम्बोधयन् अवदत् यत् श्रीमोदी सदृशस्य जनस्य आतिथ्यं सौभाग्यकरं भविष्यति। अत्रावधौ असौ भारत मॉरिशस देशयोर्मध्ये सुदृढस्थायि सम्बन्धान् उल्लिखितवान्। यूरोपीय आयोगस्य अध्यक्षः उर्सुला वॉन डेर लियेन इत्यसौ अस्य मासस्य 27 दिनाङ्कात् द्विदिवसीय यात्रार्थं भारतं प्रत्यागमिष्यति। इयं हि लियेन इत्येतस्याः भारतं प्रति तृतीया यात्रा स्यादिति विदेशमन्त्रालयः सूचितवान् यत् यात्राप्रवासे प्रधानमन्त्री नरेन्द्र मोदी उर्सुला वॉन डेर लियेन इत्यनेन साकं प्रतिनिधिमण्डलस्तरीयां वार्तां विधास्यति। पूषा कृषि विज्ञान मेलकः अद्य नवदिल्ल्यां समारब्धः। 3 दिवसात्मकस्य अस्य मेलकस्य विषयः उन्नत कृषि विकसित भारतम् इति अस्ति। एतस्मिन् कृषकेभ्यः, छात्रेभ्यः, अन्य हितधारकेभ्यश्च कृषिक्षेत्रे नवीन बीजप्रकाराः प्रौद्योगिकश्च प्रदर्शिताः। केन्द्रीय कृषि कृषक कल्याण मन्त्री शिवराज सिंह चौहानः कार्यक्रमस्यास्य उद्घाटनम् अकरोत्। अवसरेऽस्मिन् श्री चौहानः प्रोक्तवान् यत् सर्वकारः 47-200 यावत् भारतं विकसित राष्ट्रत्वेन निर्मातुम् अनवरत प्रयासरतो विद्यते इति वार्ताः।